अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। केन्द्रीयमन्त्रिणः अमितशाहस्य तमिलनाडुराज्यस्य प्रवासस्य अद्य द्वितीयं दिनं पोङ्गलमहोत्सवे असौ भवेत् सम्मिलितः। राज्ये ऐषमः विधानसभा निर्वाचनमालक्ष्य विशिष्टः कथ्यमानः अमितशाहस्य एषः प्रवासः। भारतीय तटरक्षकबलं प्राप्नुयात् अत्याधुनिकं स्वदेशि जलपोतम्। गोवा राज्ये समुद्रप्रताप इत्यस्य जलावतरणं कुर्यात् रक्षामन्त्री राजनाथ सिंहः। उन्नतप्रविधिभिः समन्वितः अस्ति समुद्रप्रताप इत्याख्यः जलपोतः। अनेकेषु राज्येषु आयोक्ष्यमाणेभ्यः विधानसभा निर्वाचनेभ्यः पूर्वं दिल्ल्यां निर्वाचनायोगस्य महत्वपूर्णम् उपवेशनमद्य। विधानसभा निर्वाचनचरणेषु अन्येषु प्रमुखप्रकरणेषु च भवेत् चर्चा। मुख्य निर्वाचनायुक्तः अथ अन्ये उच्चाधिकारिणः भवेयुः सम्मिलिताः। संयुक्तराष्ट्रसुरक्षापरिषदः आपत्कालिकम् उपवेशनमद्य। वेनेजुएला देशे संयुक्तराज्यामेरिका देशेन कृते अभियाने भवेत् चर्चा। भारतीयचिन्तनमस्ति यत् वेनेजुएला वासिनां सर्वविधसौविध्यं सुरक्षा च संकल्पिता भवेत्। ऐषमः खेलो इंडिया बीच गेम्स इत्याख्यायाः प्रतियोगितायाः समारम्भः अद्य प्रभृति केन्द्रशासितप्रदेशे दमनदीव इत्यत्र जनवरी मासस्य 11 दिनाङ्कं यावत् भविष्यति आयोजनम्। देशस्य विभिन्नभागेभ्यः क्रीडकाः भवेयुः समुपस्थिताः। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी दृश्यश्रव्यपरान्तर्जालेन 270तमीं राष्ट्रियां वालीबाल् टूर्नामेण्ट् इत्याख्यां प्रतियोगितां ह्यः उद्घाटितवान्। एतस्याः प्रतियोगितायाः आयोजनं वाराणसीस्थिते डॉ सम्पूर्णानन्द स्पोर्ट्स् स्टेडियम् इत्यत्र क्रियमाणमस्ति। जनवरी मासस्य 4 दिनाङ्कात् 11 दिनाङ्कं यावत् आयोज्यमानायां प्रतियोगितायां सहभागं कर्तुं भारतस्य विभिन्नराज्येभ्यः संस्थानेभ्यः वा 58 संख्याकानि दलानि सन्ति। एतेषु दलेषु 1000 संख्यातः अपि अधिकाः क्रीडकाः सहभागितां कुर्वन्ति इति विशेषः। एतस्यां प्रतियोगितायां संशुद्धायाः खेलभावनायाः प्रतिभायाः च उच्चमानकानां प्रदर्शनं भवेत्। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् सन्दर्भे कथितवान्, वालीबाल् क्रीडा गणभावनां जागरयति अथ भारतस्य विकासगाथा अनेन सम्पृक्ता भवति। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतं 36-2000 वर्षे आयोक्ष्यमाणायाः ओलम्पिक् प्रतियोगितायाः सज्जताक्रमे दृढतया आत्मविश्वासेन च सह अग्रेसरमस्ति। असौ कथितवान्, विगतेषु सार्धैकादश वर्षेषु देशे खेलक्षेत्रे एतादृशं परिवर्तनं जातं येन भारतं वैश्विकखेलयोजनानां पङ्क्तौ दृढं स्थानं समार्जयत्। वाराणस्यां राष्ट्रीय वालीबाल् चैम्पियनशिप इत्याख्यायाः प्रतियोगितायाः उद्घाटनकार्यक्रमे दृश्यश्रव्यपरान्तर्जालमाध्यमेन प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् 30-2000 राष्ट्रमण्डलक्रीडाः भारते आयोक्ष्यन्ते। एतेन आयोजनेन सह भारतम् ओलम्पिक्स् प्रतियोगितायाः आयोजनं कर्तुमपि सर्वथा सिद्धमस्ति इति। भारत में स्पोर्ट्स इकोसिस्टम ट्रांसफॉर्म हो रहा है। एक तरफ हम अच्छा इंफ्रास्ट्रक्चर और फंडिंग मैकेनिज्म तैयार कर रहे हैं और इसके साथ ही नौजवानों को शानदार एक्सपोजर देने के लिए भी काम कर रहे हैं। आपने गौर किया होगा, बीते दशक में कई शहरों में फीफा अंडर 17 विश्व कप, हॉकी विश्व कप, चेस से जुड़े बड़े इवेंट्स, ऐसे 20 से अधिक प्रमुख अंतर्राष्ट्रीय कार्यक्रम आयोजित किए हैं। 2030 के कॉमनवेल्थ गेम्स भी भारत में ही होने जा रहे हैं। भारत पूरी मजबूती से 2036 ओलंपिक की मेजबानी के लिए भी तैयारी कर रहा है। इसके पीछे
प्रयास है कि ज्यादा से ज्यादा खिलाड़ियों को ज्यादा से ज्यादा खेलने के मौके मिले। केन्द्रीय गृहमंत्री अमित शाह तमिलनाडु प्रवासावधौ तिरुचिरापल्ली नगरस्य पुदुकोट्टै इत्यत्र भाजपादलस्य प्रदेशाध्यक्षस्य नयनार नागेन्द्रन इत्यस्य राज्यव्यापिनः राजनीतिकाभियानस्य समापनसमारोहे सम्बोधनं कृतवान्। ऐषमः तमिलनाडुराज्ये विधानसभानिर्वाचनं सङ्कल्पितमस्ति, तस्मात् भाजपेति दलं यथाशक्ति प्रचारप्रसाराभियानं समारभत। अमितशाहः तत्रैव जनतां सम्बोधितवान्। असौ उक्तवान् यत् तमिलनाडुराज्यं शीघ्रमेव भ्रष्टतमप्रशासनात् मुक्तिं प्राप्नुयात्। अमितशाहः तत्रैव कथितवान् यत् डीएमके प्रशासनं जनतायाः विकासादिसम्बद्धेषु प्रकरणेषु सर्वथा विफलमासीत्, अथ एतस्य परिवर्तनकालः अधुना आगतः एव। भारत में सबसे करप्ट गवर्नमेंट अगर कहीं पर है तो दुर्भाग्य से वो तमिलनाडु में है। तमिलनाडु सरकार का एकमात्र उद्देश्य है स्टालिन जी के बेटे उदयनिधि को मुख्यमंत्री बनाना। मैं आज तमिलनाडु की जनता को कहने आया हूं, तमिलनाडु के अंदर अब ये परिवार की राजनीति को समाप्त करने का समय आ गया है। तावत् केन्द्रीय मन्त्रिणः अमितशाहस्य तमिलनाडुराज्यस्य प्रवासस्य अद्य द्वितीयं दिनमस्ति। अद्य च असौ पोङ्गलमहोत्सवे सम्मिलितः भवेत्। तेलंगाना विधानसभायां जी विधेयकमाधृत्य चर्चा अभवत्। एतस्मिन् अवधौ विधानसभायां भाजपेति दलस्य सदननेता अलेटि महेश्वर रेड्डी इत्यसौ विधेयकं समर्थितवान्। समर्थनक्रमे असौ एतत् विधेयकं कृषकेभ्यः, श्रमिकेभ्यः च अत्यन्तं लाभकारी प्रतिपादितवान्। सहैव असौ कथितवान् कांग्रेस कालिकायां मनरेगा इत्याख्यायां योजनायां बह्व्यः त्रुटयः आसन्, याः केन्द्रप्रशासनेन समीकृताः। एतस्मै महत्त्वपूर्णविधेयकार्थं तेलंगाना राज्यस्य भाजपा नेतारः केन्द्र प्रशासनम् अथ प्रधानमन्त्रिणं मोदिनं प्रति धन्यवादवचांसि प्रकटितवन्तः। 125 दिन एक तरफ रोजगार मिलती है तो दूसरी तरफ उसका मटेरियल कंपोनेंट से यहाँ पर एसेट बिल्डअप होता है। पिछले सरकार में जो MNREGA के नाम से लाया गया था उनमें कई इश्यूज थे और कई लैप्सेस थे। तो ये राम जी को हम स्वागत करते हैं। इससे हम मोदी जी को हम धन्यवाद भी देते हैं कि ऐसी बिल लाकर इन गरीबों के साथ मोदी जी का सरकार खड़ी है। हरियाणा राज्यीयः मुख्यमंत्री नायब सिंह सैनी उक्तवान् यत् कांग्रेस अथ आम आदमी पार्टी इत्यनयोः प्रशासनेन पञ्जाबवासिनां याः आशाः आसन् ताः पूर्णाः न कृताः। असौ आरोपं ख्यापितवान् यत् उभाभ्यामपि दलाभ्यां जनतायाः समक्षं प्रतिज्ञाः तु कृताः, परं प्रतिज्ञापूर्णार्थं किमपि कार्यं न कृतं। वस्तुतः दायित्वनिभालनस्य अपेक्षया एते दले भ्रष्टाचारे लिप्ते जाते। नायब सिंह सैनिः उक्तवान् यत् भारतीय जनता पार्टी इत्येतत् एव एकमात्रं तादृशं दलमस्ति यत् पञ्जाबराज्यं देशस्य शीर्षराज्यत्वेन प्रतिष्ठापनपरां क्षमतां धत्ते इति। पंजाब को जो अपेक्षाएं सरकारों से थी, चाहे वो कांग्रेस की सरकार हो चाहे आम आदमी की सरकार हो, क्योंकि इन्होंने लोगों के साथ झूठ बोल करके वोट लेने का काम किया है, परंतु जो बातें कही गई, जो वायदे किए गए, ना तो कांग्रेस ने पूरे किए ना आम आदमी ने किए। पूरे करने की बजाय भ्रष्टाचार के अंदर लिप्त हो गए और लोग उसी जो सोचते रहे कि ये सुविधाएं देंगे, परंतु इन्होंने सुविधाएं नहीं दी। भारतीय जनता पार्टी ही पंजाब को देश का नंबर 1 का सूबा बना सकती है। भारतीय तटरक्षक बलम इतोपि सुदृढ़ं भवति।
यतः स्वदेशिकः समुद्रप्रताप इत्यभिनामधेयकः प्रदूषणनियन्त्रणपोतः जलावतरितः अद्य भवेत्। रक्षामन्त्री राजनाथसिंहः गोवाराज्यस्थिते तटरक्षकबले अस्य जलपोतस्य जलावतरणसम्बद्धे कार्यक्रमे उपस्थितः भवेत्। अयं जलपोतः गोवा शिपयार्ड लिमिटेड इत्यनेन समवायेन निर्मितः अस्ति। सामुद्रिकप्रदूषणनियन्त्रणार्थं निर्मितः एषः जलपोतः आपत्प्रतिक्रियार्थमपि सज्जः अस्ति। समुद्रप्रताप इत्यभिनामधेयकः जलपोतः प्रदूषणनियन्त्रणेन साकमेव अत्याधुनिकैः शस्त्रैः सहापि सुविधाभिः च युक्तः अस्ति। अनेकेषु राज्येषु आयोक्ष्यमाणेभ्यः विधानसभानिर्वाचनेभ्यः पूर्वम् अद्य दिल्ल्यां निर्वाचनायोगस्य महत्त्वपूर्णम् उपवेशनं भवेत्। तावत् विधानसभानिर्वाचनचरणेषु अन्येषु प्रमुखप्रकरणेषु च अत्र चर्चा भवितुमर्हति। उपवेशने मुख्यनिर्वाचनायुक्तः अथ अन्येपि उच्चाधिकारिणः सम्मिलिताः भवेयुः इति सूचना आगता। वेनेजुएला देशे साम्प्रतिके एव समये जातं घटनाक्रमं निध्याय भारतेन चिन्ता प्रकटिता। तावत् एतस्मिन् सन्दर्भे विदेशमन्त्रालयेन स्ववक्तव्यं प्रकाशितं यत् भारतं सततं एतस्मिन् घटनाक्रमे सूक्ष्मतया दृष्टिं सन्धारयति इति। विदेशमन्त्रालयेन अग्रे कथितं यत् भारतं वेनेजुएला देशस्य जनानां कल्याणार्थं सुरक्षार्थं च स्वसमर्थनं प्रददाति। मन्त्रालयः समाश्वासितवान् यत् कराकास स्थितः भारतीयदूतावासः भारतीयसमुदायस्य जनैः समं सम्पर्कं साधयति अथ सर्वविधसहायतार्थं तत्र तत्परः अस्ति इति। अद्य प्रभृति ऐषमः खेलो इंडिया बीच गेम्स इत्याख्यायाः प्रतियोगितायाः समारम्भः भवेत्। केन्द्रशासितप्रदेशे दमनदीव इत्यत्र जनवरी मासस्य 11 दिनाङ्कं यावत् अस्याः प्रतियोगितायाः आयोजनं भविष्यति। देशस्य विभिन्नभागेभ्यः 1300 संख्याकाः क्रीडकाः एतस्यां प्रतियोगितायाम् उपस्थिताः भवेयुः इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।